नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारत पाकिस्तान राष्ट्र संघर्षे पाकिस्तान राष्ट्रं प्रति तुर्की राष्ट्रेण कृतं साहाय्यं विरुध्य महाराष्ट्र राज्यस्य पूनानगर फलव्यापारिणः तुर्की राष्ट्रात् आयातानि आपिൾ फलानि विरुध्य एव व्यापारिणः तेषां राज्यस्नेहं प्रकटयामासुः। प्रतिवर्षं फलपाककाले 1,000 प्रभृति 2,000 कोटिरूप्यकाणाम् आपिൾ फलानि पूना फलव्यापारशालायां विक्रयार्थम् आगच्छन्ति। तुर्की भूचलनवेलायां भारत राष्ट्रं धनसाहाय्यम् आचर्य स्वस्य कर्तव्यं निर्वहति स्म, किन्तु भारत पाकिस्तान संघर्षवेलायाम् अनावृतरूपेण एव तुर्की राष्ट्रम् आयुधानि रक्षिपुरुषान् च दत्त्वा पाकिस्तान राष्ट्रस्य साहाय्यम् आचरितवान्। एते विकाराः एव पूना फलव्यापारिणः तुर्की राष्ट्रं विरुध्य फलक्रये निरोधनं कृतवन्तः। श्वः रात्रौ तिरुवल्ला बीवरेजस् शालायां सञ्जातायां बृहदग्निबाधायां प्रासादः निगायश्च विनाशं प्राप्तः अस्ति। तिरुवल्लादेशात् 7 अग्निशमनसेना विभागः आगत्य एव अग्निं नियन्त्रणे विधेयं कृतवान्। प्रासादस्य बहिर्भागे आग्निककर्मवेलायामेव अग्नेः आविर्भावः अजायत इति ज्ञायते। धन्यवादः।